శ్రీమాత్రే నమః. శ్రీ గురుభ్యో నమః. శివాయ గురువే నమః. సౌందర్యలహరి 6వ శ్లోకం నుంచి. ధన పౌష్పం మౌర్వీ మధుకరమయీ పంచవిశిఖాః వసంత సామంతో మలయమరుదాయో ధనరథః తథాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపాం అపాంగాతే లబ్ధ్వా జగదిదమనంగో విజయతే. వనత్కాంచీదామా కరికలభకుంభస్తననతా పరీక్షీణా మధ్యే పరిణతశరశ్చంద్రవదనా ధనుర్బాణాన్ పాశం శృణిమపి దధానా కరతలైః పురస్తాదాస్తాన్నః పురమధితురాహో పురుషికా సుధాసింధుర్मध्ये సురవిటపి భాటి పరివృతే మణిద్వీపే లీపో పవనవతి చింతామణిగృహే శివాకారే మంచే పరమశివ పర్యంక నిలయాం భజంతి త్వాం ధన్యాః కతిచన చిదానందలహరీం. మహీమూలాధారేకమపి మణిపూరే కుతవహం స్థితం స్వాధిష్ఠానే హృదిమరితమాకాశముపరి మనోభిభ్రూमध्ये सकलमपि भित्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसे. सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्यष्ठवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि विभिन्नाभिः सिंहो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलया त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः. त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः. यदा लोकोत्सुक्य दमरललनायान्ति मनसा तपोऽपि द्विष्पापामपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति सकसः. गडद्वेणीबन्धाः कुचकलसविस्रस्तसिचयाः हठात्कृत्यत्कान्त्यो विगलितदुकुला युवतयः शितौ सत्पञ्चादशसमुद्रिकपञ्चाशदुदके हुतासे द्वाषष्टि चतुरधिकपञ्चाशदनिके द्विविद्विषत्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूकास्तेषामप्युपरि तव पादाम्बुजयुगं सरस्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्रानस्फटिकघुटिका पुस्तककरं सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरमधुरीणाः पणिथयः. कवीन्द्राणां चेत कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिक्वार्भिर्धरति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याध्याभिस्त्वां सहजननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः ध्रुवं सर्वाभुर्वि मणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य दवदनहरिणशालीननयनाः सहोर्वस्यावस्याः कतिनगीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमतस्तत्य तदथो हराख्यं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासि भ्रमयति रवीन्द्रस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं रुधित्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं समयति शकुन्थादिपैव बुधक्लिष्ट्वान् दृष्ट्या सुखयति सुधाधारशिरया. ॐ ह्रीं ह्रीं श्रीं श्रीमात्रे नमः. श्रीमात्रे नमः. श्रीमात्रे नमः. मदक्षरपदभ्रष्टं मात्राहीनन्ति यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमस्तुते.